श्री नृसिंह प्रातस्मरणम्। प्रातस्मरामि नृहरिं च अनन्तमाद्यम्, लक्ष्याश्रिताङ्गममलं सुरसङ्घबन्धम्। यत्पादनिर्गतजलं जलमूर्ध्निधारी, श्रीशङ्करेण सततं दुरितापहारी। प्रातस्मरामि भुवनत्रयपालनाथ, स्तम्भं हिरण्यकशिपोः प्रविदारणाय, भित्वानखैरजनीयेन तमार्तबन्धुम्। प्रह्लादरक्षणपरं करुणैकसिन्धुम्। प्रातस्मरामि फणिराजफणातपत्रम्, पीताम्बरं त्रिनयनं कृतसच्चरित्रम्। चक्रं च शङ्खममलाब्जदादधानम्, दौर्भिः सुवर्णमणिभूषणराजमानम्। प्रातस्मरामि सितकण्ठमपापशीलम्, क्षीराब्धिमध्यनिलयं हृतशत्रुजालम्। ब्रह्मात्मजादिमुनिभिस्तुतमुग्ररूपम्, नारायणं मुररिपुं विविधस्वरूपम्। प्रातस्मरामि धृतदैत्यवरान्त्रमालम्, दीर्घस्वरप्रचकितारिवलोकजालम्। घोरास्यलोलरसनं हरिमाप्तकामम्, श्वासानिलक्षुभितवारिनिधिप्रकामम्। यश्लोकपञ्चकमिदं प्रातर्नित्यं पठेन्नरः, तस्मै नरहरिः सर्वं मनोभीष्टं प्रयच्छति।